శ్రీకృష్ణ పరబ్రహ్మణే నమః. శ్రీమద్భగవద్గీత షష్ఠోऽధ్యాయः. ఆత్మసంయమయోగः. శ్రీభగవానువాచ అనాశ్రితः కర్మఫలం కార్యం కర్మ కరోతి యః స సన్యాసీ చ యోగీ చ న నిర్విఘ్నేన చాక్రియః. యం సన్యాసమితి ప్రాహుః యోగం తం విద్ధి పాండవ. న హ్యసన్యస్త సంకల్పో యోగీ భవతి కశ్చన. ఆరురుక్షోర్మునేర్యోగం కర్మకారణముచ్యతే. యోగారూఢస్య తస్యైవ శ్రమః కారణముచ్యతే. యదా హిన్నేంద్రియార్థేషు న కర్మ స్వను షజ్జతే సర్వసంకల్పసన్యాసీ యోగారూఢస్తదోచ్యతే. ఉద్ధరేదాత్మనాత్మానం నాత్మానమవసాదయేత్. ఆత్మైవ హ్యాత్మనో బంధు ఆత్మైవ రిపురాత్మనః. బంధురాత్మా మనస్తస్య येनात्मैवात्मना जितः. अनात्मानस्तु शत्रुत्वे वर्ततेऽत्मैव शत्रुवत्. जितात्मनः प्रशान्तस्य परमात्मा समाहितः. शीतोष्णसुखदुःखेषु तथा मानावमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः. युक्त इत्युच्यते योगी समलोष्टाश्च काञ्चन. सुहृन्मित्रोदासीन मध्यस्थद्वेषबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते. योगी युञ्जूत सततमात्मानं रहसि स्थितः. एकाकी यतचित्तात्मा निराशीरपरिग्रहः. शुचौ देशौ प्रतिष्ठाप्य स्थिरमानसमात्मनः. नातृच्छिद्रं नातिनीचं चैलाजिनकुशोत्तरं. तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्वासने युञ्ज्यात् योगमात्मविशुद्धये. समं कायशिरोग्रीवं धारयन्नचलं स्थिरः. सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्च नवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः. मनसंयम्य मच्चित्तो युक्त आसीत मत्परः. युञ्जन्नेवं सदात्मानं योगी नियतमानसः. शान्तिनिर्वाणपरमां संस्थामधिगच्छति. नात्यस्नतस्तु योगीस्ति न चैकान्तमनस्नतः. न चातिस्वप्नशीलस्य जागृतो नैव चार्जुन. युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः. यदा विनीतं चित्तमात्मनेवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते. तदा यथा दीपो निवातस्थो निगते सोपमा श्रुता. योगिनो यतचित्तस्य युञ्जते योगमात्मनः. यत्रोपरमते चित्तं निरुद्धं योगसेवया. यत्र चैवात्मनात्मानं पश्यन्मात्मनि तुष्यति. सुखं मात्यन्तिकं यत्त बुद्धिर्ग्राह्यमतीन्द्रियं वेत्ति. यत्र न चैवायं स्थितश्चलति तत्त्वतः. यं लब्ध्वा च परं लाभं मन्यते नाधिकं ततः. यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते. तं विद्या दुःखसंयोगं वियोगं योगसंयुतं. स निश्चयेन योक्तव्यो योगो निर्विण्णचेतसा. संकल्पप्रभावान् कामान् त्यक्त्वा सर्वान् शेषतः. मनसैवेन्द्रियग्रामं विनियम्य समन्ततः. शनैरुपरमे बुद्ध्या धृतिगृहीतया. आत्मसंस्थं मनः कृत्वा न किंचिदपि चिन्तयेत्. यतो निश्चरति मनश्चञ्चलमस्थिरं ततो
तात्मन्येव वसं नयेत् प्रशान्तमनहं हेनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्श मत्यत्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगसुयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमाश्रितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौ मम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्ता साम्येन मधुसूदन एतस्वाहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम् चञ्चलं हि मनः कृष्ण प्रमाधि बलवदृढं तस्याहं निग्रहे मन्ये वायोरिव सुदुष्करं श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मनो योगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयति श्रद्धयोपेतो योगाश्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्छिन्नो भयविभ्रष्टा चिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि एतन्मा संशयं कृष्ण चेत्तुमर्हस्यशेषत द्वदन्यसंशयस्य चेतानुहृपपद्यते श्रीभगवानुवाच पार्थनैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत्कश्चि दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोका नृषित्वा सरस्वती समाः शुचिनां श्रीमतां गेहे योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते दैहिकं यतते च ततो भूय संसिद्धौ कुरु नन्दनः पूर्वाभ्यासेन तेनैव ह्रियते ह्यवसोऽपि सः जिज्ञासुरसि योगस्य शब्दब्रह्मादि वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्धकिल्बिषः अनेकजन्म संसिद्ध ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समयुक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः समाप्तः।